गंधद्वारां नित्यपुष्टां करीशिनीं ईश्वरेकं सर्वभूतानां त्वामिह पक्वये श्रियं श्रीगन्धां धारयामि आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः राक्षपुण्डरीकानि समुद्रस्य गृहाय मे अलङ्करणार्थं क्षदान् समर्पयामि वै पूजयामि ओं गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षयाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः गणदेवताभ्यो नमः नानाविध परिमलपत्र पुष्पाक्षतनाम पूजां समर्पयामि धूपमार्ग्रापयामि ओं वनस्पत्युर्भवे दिव्यै नानागन्धैः संविदः आग्रेयं सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमार्ग्रापयामि साज्यन्त्रभक्त संयुक्तं वह्निना योजितं प्रियं गृहाण मङ्गलं दीपं त्रैलोक्यं दिविरावः भक्त्या देवप्रयच्छामि देवाय परमात्मने त्राहिमान् नरकात् घोरा दिव्य ज्योतिनमोस्तुते दीपं दर्शयामि कान्तसुधा आचमनीयं समर्पयामि ओं प्रोक्ष्या परिशिक्षा पुण्डरीकाक्षाय नमः ओं सत्यं दुर्देन वर्षिंचामि अमृतमस्सु अमृतो वत्सरमसि गणदेवताभ्यो नमः काश्मीरफलान् निवेदयामि ओं प्राणाय स्वाहा उपानाय स्वाहं व्यानाय स्वाहा उदाराय स्वाहं समानाय स्वाहा मध्ये मध्ये पान् समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि मुखे आचमनीयं समर्पयामि मुखे फलस्य कर्पूरे नागवल्लीदलैर्मुक्तासुरसमायुक्तं ताम्बूलं प्रतिगृहीतां ताम्बूलं समर्पयामि ताम्बूलचरणान्तरशुद्ध आचमनीयं समर्पयामि व्यवसानेति एकदा ब्रह्मणोपहारति एकदैव यजमानाय श्रेयो दधाति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमे ऐष्टिकं राज्य महाराज्यमाधिपत्यम् आनन्दमङ्गलकर्पूर नीराजनं दर्शयामि नीराजनमुखे शुद्ध आचमनीयं समर्पयामि మన పిల్లలు ఉండమును ఒరే లేన్ తోభ్య నమః श्रीमद्रमारमण गोविंदो हर दाय महनीय गुणात्मने चक्रवर्ती धनुजाय सार्वभौमाय मंगलम साय मंगलम आनंद मंगल कर्पूर नीराजनं दर्शयामि छत्रमाच्छादयामि चामरं वीचयामि गीतं श्रावयामि अश्वान् आरोहयामि गजान् आरोहयामि समस्त राजोपचार शक्तोपचार तत्वोपचार पूजां समर्पयामि एसएस मुच्चाद नामोक्षाद पूजा क्रिया न्यूनं संपूर्णतां यात् संजोन्नेतमचितं मंत्रहीनं क्रियाहीनं भक्तिहीनं पूजितं मया देवा परिपूर्णं तदस्तुते अनया ध्यान आवाहनादि षोडशोपचार पूजया जवसर नैवेद्याय भगवान् सर्वात्मकः कंकणदेवता सुप्रीता सुप्रसन्ना वरदा भवतु उत्तरे शुभकर्मण्य विघ्नमस्तु भवन्तो प्रभवन्तु उत्तरे शुभकर्मण्य विघ्नमस्तु शतमानं भवति सदाय पुरुषः सतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धान्यं धनं पशुं बहुपत्र लाभं शत संवत्सरं दीर्घमायुः या भजन्त्रीलु వర్షం పడకుండా ఉంటుంది అది వర్షం పైన వచ్చే టైం వస్తాం కళ్యాణ మండపాల కన్నా ఇటువంటిది బెటర్ అండి. అయితే ఎండాకాలం పనికొస్తుంది. వాళ్ళ అమ్మ తినప్పుడు కూడా ఇట్నే పెట్టాడు పగలు. అయితే ఆ రోజు బఫే పెట్టాడు. ఇవాళ బఫే లేదట్టుంది. ఎందుకని మటన్ కదా పరిమళపత్ర పుష్పాక్షతనామ పూజాం సమర్పయామి. విజయ్ కూడా ఉంది బైక్ లేచి పట్టుకోండి.